अथ श्रीदुर्गासप्तशती प्रथमोस्तवः विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपं। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघान्, शूलं भुशुण्डीं शिरः, शङ्खं सन्दधतीं करे स्त्रिनयनां, सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमाश्यपाददशकां, सेवे महाकालिकां, यामास्तोत्स्वपिते हरौ कमलजो, हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामयि तदुत्पत्तिं विस्तराद् गदतो मम, महामायानुभावेन यथा मन्वन्तराधिपः, स बभूव महाभागः सावर्णिस्तनयो रवेः। स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः, सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजाः पुत्रानिवौरसान्, बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा, तस्य तैर्भवद्युद्धमतिप्रबलदण्डिनः, न्यूनैरपि शतैर्युद्धे कोला विध्वंसिभिर्जितः, ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः, अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः, कोशो बलमचापहृतं तत्रापि स्वपुरे ततः, ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हैमारुह्य जगाम गहनं वनं, स तत्राश्रममद्राक्षी द्विजवर्जस्य मेधसः, प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं, तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः, इतश्चेतश्च विचरस्तस्मिन् मुनिपराश्रमे, सोचिन्तयत्तदा तत्र ममत्वाकृष्टते चेतनः, मत्पूर्वहि पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैर्सद्वृत्तैर्धर्मतः पाल्यते न वा, न जाने स प्रधानो मे शूरहस्ति सदा मदः, मम वैरिवशमयातः कान् भोगानुपलक्ष्यते, ये ममानुगता नित्यं प्रसादधनभोजनैः, अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहिभृताम्, असम्यग्वैशीलस्तैः कुर्वद्भिः सततं व्ययं, सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः, तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः, स पृष्टस्तेन कस्त्वम्भो हेतुश्चागमनेत्रकः, सशोक इव कस्मात् त्वं दुर्मना इव लक्षसे, इत्याकर्ण्य वचस्तस्य भूपतेः प्रणयोदितम्। प्रत्युवाच शतं वैश्यः प्रश्रयावनतो नृपं, वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले, पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः, विहीनश्च धनैर्दारैः पुत्रैराधाय मे धनम्, वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः, सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां, प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः, किं नु तेषां गृहे क्षेमं अक्षेमं किं नु साम्प्रतं, कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः, तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम्। वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः, किं करोमि न बध्नाति मम निष्ठुरतां मनः, यहि सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः, पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः, किमेतन्नाभिजानामि जानन्नपि महामते, यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु, तेषां कृते मे निःश्वासो दौर्मनश्च च जायते, करोमि किं यन्नमनस्तेषु प्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ, समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः, कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम्, उपविष्टौ कथाः कश्चित् चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवन् स्वामहं पृष्टुमिच्छामेकं वदस्व तत्,
दुःखाय यन मे मनसः स्वचित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्यङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोञ्जितः स्वजनेन च सत्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यस्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्छ वचंसुषु कणमोक्षाद्रितान् मोहान् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साभिलाषाः सुतान् प्रति लोभा प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तथा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्माश्याष्ट किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततत् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थं माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कार्णवीकृते आस्तीर्य शेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतौ स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां तामेकाग्रहृदये स्थित विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोष्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्रीः त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणा भुसुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सद्सद्वाखिलात्मिके तस्य सर्वस्यासक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वर विष्णुः शरीरग्रहणं महमीशानमेव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैश्वैरुदारेर्देवि संस्तुता मोहयैतो दुराधर्षा वसुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच
एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णुप्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उतस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि सैनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्मानामतिवीर्यपराक्रमौ क्रोधरक्ते क्षणा वक्तुं ब्रह्माणं च नितोद्यमौ सम्मुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्मत्तौ विदितामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्य ताभ्यां कथितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओम् जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये प्रथमोस्तवः मां जगदम्बार्पणमस्तु।